सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते। देवी नारायणीयं दशकं 26 सुरतकथा। राजा पुरासीत् सुरताभिधान स्वारोचिषे चैत्रकुलावतंसक मन्वन्तरे सत्यरतो वदान्यक सम्यक् प्रजापालनमात्रनिष्ठक वीरोऽपि दैवात् समरे सकोला विद्वंसिभिः शत्रुबलैर्जितः सन् त्यक्त्वा स्वराज्यं वनमेत्य शान्तं सुमेधसं प्राप मुनिं शरण्यं तपोवनं निर्भयमावसन् दृच्छायाश्रितक शीतलवातपृक्तक स एकदा राज्यगृहादिचिन्ता पर्याकुलः कञ्चिदपश्यदार्थं राजा तमूचे सुरतोऽस्मि नाम्ना जितो रिभिर्भ्रष्टविभूतिजालक गृहादिचिन्तामतितान्तरङ्गः कुतोऽसि कस्त्वं वद मां समस्तं श्रुत्वेति स प्रत्यवदत् समाधीनामास्मि वैश्यो कृतसर्ववित्तक पत्नी सुताद्यै स्वगृहान् निरस्तक तथापि सोत्कण्ठमिमान् स्मरामि अनेन साकं सुरतो विनीतो मुनिं प्रणम्याह समाधिनाम गृहान् निरस्तोऽपि गृहादिचिन्तां करोति सोत्कण्ठमयं महर्षे ब्रह्मैव सत्यं परमद्वितीयं मिथ्या जगत् सर्वमिदं च जाने तथापि मां बाधत एव राज्य गृहादिचिन्ता वदतस्य हेतुम् ऊचे तपस्वी शृणु भूपमाया सर्वस्य हेतुः सगुणा गुणा सा बन्धं च मोक्षं च करोति सैव सर्वेऽपि माया वशगा भवन्ति ज्ञानं हरेरस्ति विदेश्च किन्तु क्वचित् कदाचिन्मिलितौ मितस्तौ विमोहितौ कस्त्वमरेणुकस्त्वम् एवं विवादं किल चक्रतु स्म ज्ञानं द्विदैकं त्वपरोक्षमन्यत् परोक्षमप्येतदवेहि राजन् आद्यं महेश्या कृपया विरक्त्या भक्त्या महत्सङ्गमतश्च लभ्यं य एतदाप्नोति स सर्वमुक्तो द्वेषश्च रागश्च न तस्य भूपः ज्ञानं द्वितीयं खलु शास्त्रवाक्य विचारतो बुद्धिमतैव लभ्यं क्षमादिहीनो न च शास्त्रवाक्य विचारमात्रेण विमुक्तिमेति देव्याः कटाक्षे लभते च भुक्तिं मुक्तिं च सा केवल भक्तिगम्या सम्पूज्यतां साकमनेन दुर्गां कृत्वा प्रसन्नां स्वहितं लभस्व श्रुत्वा मुनेर्वाक्यमुभौ महेशी त्वां पूजयामास तुरिद्धभक्त्या वर्षद्वयान्ते भवतीं समीक्ष्य स्वप्ने सतोषावपि तावतृप्तौ दिदृक्षया जागृति चापि भक्तौ आचेरतुर्द्वौ कठिनव्रतानि वर्षत्रयान्ते सुमुखीं प्रसन्नां त्वां वीक्ष्यतौ तुष्टुवतुः प्रकृष्टौ दैवात् समाधिस्त्वदनुग्रहेण लब्ध्वा परं ज्ञानमवापमुक्तिं भोगाविरक्तः सुरतस्तु शीघ्रं निष्कण्टकं राज्यमवाप भूयः मन्वन्तरे भूपतिरष्टमे स सावर्णिनामा च मनुर्बभूव त्वं भुक्तिकामाय ददासि भोगं मुमुक्षवे संसृतिमोचनं च किञ्चिन्न पृच्छामि परं विमूढो नमामि ते पादसरोजयुग्मम् ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः दशकं 27 शताक्षि अवतारम् दैत्यः पुरा कश्चन दुर्गमाख्यः प्रसादितात् पद्मभवात् तपोभिः अवैदिकं वैदिकमप्यगृह्णान् मन्त्रं समस्तं दिविषज्जयैषि वेदे गृहीते दितिजेन विप्राका श्रुतिस्थिरा विस्मृतवेदमन्त्राः सान्ध्यानि कर्माण्यपि नैव चक्रुः क्षितिस्त्ववेदाध्ययना बभूव कृतेषु मन्त्रेषु अखिलेषु पूजा यज्ञादिभूमौ न कृतं मनुष्यैः सुराशक्तास्तदलाभकिन्ना दैत्येन युद्धे बलिना जिताश्च त्यक्त्वा दिवं ते गिरिगह्वरेषु निलीय वर्षाणि बहूनि निन्युः वृष्टेरभावात् धरणी च शुष्क जलाशयातर्ष निपीडिता भूत् सर्वे तृषार्ताश्च हिमाद्रिमेत्य त्वां ध्यानपूजा नुतिभिर्भजन्तः प्रसाद
प्रसादयामासुरनेककोटि ब्रह्माण्डकर्त्रीमखिलार्तिहन्त्रीं दृष्टा दयाद्राक्षिशता त्वमेभिः कृपाश्रुवर्षै नवरात्रमूर्व्यां जलाशयान् पूर्णजलांशकर्तः जनाशताक्षीत्यभिधां ददुस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते क्षुत्पीडितानां च चराचराणां सर्वत्र नानाविधमन्नभीष्टं स्वादूनि मूलानि फलानि चादाः शाकम्भरीति प्रतिता ततो भूः दैत्यस्तु विज्ञाय समस्तमस्त्रशस्त्रैः ससैन्यः प्रहरन् वपुस्ते रणाङ्कणे सायकविद्धगात्रः सशब्दमूर्व्यां तरुवत्पपात स चासुरात्मा खलु वेदमन्त्रान् चिरं पठस्त्वाम् अभिवीक्ष्यमाणः गतायुराविश्य परात्मनि त्वयि अवापमुक्तिं मिषतां सुराणां वेदान् कृतानब्ज भवानने त्वं पुनश्च निक्षिप्य जगत्सुरक्षां कृत्वानुता देवगणै नरैश्च तुष्टातिरोभुः करुणार्द्रनेत्रा भक्तस्य वै दुर्गतिनाशिनी त्वं सुखप्रदा दुर्गमहन्त्री मातः दुर्गेति नाम्ना विदिता च लोके विचित्ररूपास्तव देवि लीलाः कोऽप्यस्ति चित्ते मम दुर्गमोऽयं ज्ञातस्त्वया नैव मया तु देवी यः सन्ततं द्रुह्यति मे तमाशु संहृत्य मां रक्ष नमो नमस्ते ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः दशकं 28 शक्ति अवमान दोषं हालाहलाक्यान् असुरान् पुरातु निजग्रतुर्विष्णु हरौ रणाते स्वेनैव वीर्येण जयोऽयमेवं तौ मोहितौ दर्पमवापतुश्च ततो विदिस्तौ तरुवद्विचेष्टौ तेजो विहीनौ अभिवीक्ष्य भीतः निमीलिताक्षः सकलं विचिन्त्य जानन् सुतान् दक्षमुखानुवाच पुत्रा हरिं पश्यत दुर्जटिं च यौनष्टशक्ति खलु शक्तिकोपात् ततो जगद्भारयुतोऽस्मि यूयं शक्तिं तपोभिः कुरुतः प्रसन्नां शक्तेः प्रसादेन हि पूर्ववत्तौ स्यातां यशो वृद्धिरणेन व स्यात् शक्तिश्च यत्रावतरत्यमोघम् एतत् कुलं याति कृतार्थतां च शक्तेः कटाक्षे जगतोऽस्तु भद्रम् एवं निशम्याशु हिमाद्रिमेत्य दक्षादयो ध्यानजपादिभिस्त्वाम् आराध्य भक्त्याब्दशतानि निन्युः दृष्टा पुरस्तैस्तु नुता त्वमात भीत्यालमात्या च हितं ददामि गौरी च लक्ष्मीश्च ममैव शक्तिः तेषां भवे प्राक् हरये च दत्ते तौ शक्तिसाहायत एव दैत्यान् निजग्नतु सत्यमिदं तुताभ्याम् हा विस्मृतं शक्त्यवमानदोषात् विनष्टशक्ति खलु तावभूतां तौ पूर्ववत्स्तामिह शक्तिरेका जायेत दक्षस्य कुले मदीया क्षीराब्दितोऽन्या च पुरारिराद्यां गृह्णातु पश्चादितरां च विष्णुः सर्वे स्वशक्तिं परिपूज्य माया बीजादिमन्त्रान् विधिवज्जपन्तः विराट् स्वरूपं मम रूपमेतत् सच्चित् स्वरूपं च सदा स्मरेत प्रयात तुष्टा जगतां शुभं स्यात् एवं त्वमाभाष्य तिरोददात कारुण्यतस्ते गिरिशो हरिश्च शक्तावभूतां निजकर्म कर्तुं मातः कटाक्ष मयि ते पतन्तुः मामास्तु मे शक्त्यवमान पापं सर्वान् स्वधर्मान् करवाण्यभीतो भद्रं मम स्यात् सततं नमस्ते ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः दशकं 29 देवी पीठोत्पत्ति अतैकदा दृश्यत दक्षगेहे शाक्तं मखस्तच्च बभूव बाला विज्ञायते शक्तिमिमां जगत्सु सर्वेऽपि हृष्टा अभवत् क्षणश्च दक्षस्वगेहा पतितां चकार नाम्नां सतीं पोषयति स्म तां सख स्मरन् वचस्ते गिरिशाय काले प्रदायतां द्वौ समतोषयच्च एवं शिवशक्तियुतः पुनश्च बभूव गच्छत्सु दिनेषु दक्षः दैवात् शिवद्वेषमवापदेहं तत्पोषितं स्वं विजहौ सती च दुःखेन कोपेन च हासतीति मुहुर्वदन्नुद्धृतदारदेहः बभ्राम सर्व
सर्वत्र हरः सुरेषु पश्यत् सुषाङ्गी शिवमन्वचारीत् रुद्रां स विन्यस्त सती शरीरं विष्णुः शरौगैर्बकुशश्चकर्त एकैकशः पेतुरमुष्य कण्डा भूमौ शिवे साष्टशतं स्थलेषु यतो यतः पेतुरिमे स्थलानि सर्वाणि तानि प्रतितानि लोके इमानि पूतानि भवानि देवी पीठानि सर्वागहराणि भान्ति त्वमेकमेवाद्वयमत्र भिन्ननामानि धृत्वा खलु मन्त्रतन्त्रैः सम्पूज्यमाना शरणागतानां भुक्तिं च मुक्तिं च ददासि मातः निर्विण्णचित्तः ससति वियोगात् शिवस्मरं स्वां कुहचिन्निषिन्नः समाधिमग्नो भवदेशलोकः शक्तिं विनाः विरसोलसश्च चिन्ताकुला मोहधियो विशीर्णतोषामकारोगनिपीडिताश्च सौभाग्यहीना विगताभिलाषाः सर्वे सदोद्विग्नहृदो बभूवुः शिवोऽपि शक्त्या सहितः करोति सर्वं वियुक्तश्च तया जड स्यात् मामास्तु मे शक्ति वियोग एष दासोऽस्मि भूयो वरदे नमस्ते ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः दशकं 30 श्री पार्वती अवतारम् समाधिमग्ने गिरिशे विरिञ्चा तपः प्रसन्नात् किल तारकाख्यः दैत्यो वरं प्राप्य विजित्य देवान् स बान्धवः स्वर्गसुखान्य भुङ्क्त वरैः स भर्गौ रसपुत्रमात्र वद्यत्वमाप्तोऽस्य च पत्न्यभावात् सर्वाधिपत्यं स्वबलं च मोहान् मत्तो भृशं शाश्वतमेव मेने नष्टा किला श्रीहरये सुरास्ते निवेदयामासुरशेष दुःखम् स चाकदेव अनयेन नूनम् उपेक्षते नो जननी कृपाद्रा तद्विस्मृतेर्जातमिदं करेण यष्ट्या च या ताडयति स्वपुत्रं तामेव बालस्य निजेष्टदात्रीं सास्रं रुदन् मातरमभ्युपैति माता हि न शक्तिरिमां प्रसन्नां कुर्याम भक्त्या तपसा च शीघ्रं सर्वापदस्सैव हरिष्यतीति श्रुत्वा मरास्वां नुणुवुर्महेशी निशम्य तेषां श्रुतिवाक्यगर्भ स्तुतिं प्रसन्ना विबुधां स्वमात अलं विषादेन सुराः समस्तं जाने हरिष्यामि भयं द्रुतं वः हिमाद्रिपुत्री विबुधास्तदर्थं जायेत गौरी मम शक्तिरेका सा च प्रदेया वृषभध्वजाय तयो सुतस्तं दितिजं च हन्यात् इत्थं निशम्यास्तभयेषु देवेषु अभ्यर्थिता देवी हिमाचलेन त्वं वर्णयन्ती निजतत्त्वमेभ्यः प्रदर्शयामासित विश्वरूपम् अम्मे नारायणा देवी नारायण लक्ष्मी नारायण भद्रे नारायण अम्मे नारायणा देवी नारायण लक्ष्मी नारायण भद्रे नारायण अम्मे नारायण देवी नारायण लक्ष्मी नारायण भद्रे नारायण सहस्रशीर्षं च सहस्रवक्त्रं सहस्रकर्णं च सहस्रनेत्रं सहस्रहस्तं च सहस्रपादम् अनेकविद्युत्प्रभमुज्ज्वलं च दृष्ट्वेदमीश्वर्य किलैर्भियोक्ता त्वं चोपसंहृत्य विराट् स्वरूपं कृपावती स्मेरमुखी पुनश्च निवृत्तिमार्गं गिरये न्यगादीः उक्त्वा किलं संसृतिमुक्तिमार्गं सुरेषु पश्यत्सु तिरोददात श्रुत्वा द्रिमुख्यास्तव गीतमुच्चैर्देवा जपध्यानपरा बभूवुः अतैकदा प्रादुरभूत् हिमाद्रौ शाक्तं महो दक्ष गृहे यथा प्राक् क्रमेण तद्देवी बभूव कन्या सा पार्वतीति प्रतिता जगत्सु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते हिमाद्रिनैषा च हराय दत्ता तयो सुतस्कन्द इति प्रसिद्धः सतारकाख्यं दितिजं निहत्य ररक्ष लोकानखिलान् महेशी दुर्वासशापबलेन शक्रो नष्टा किल श्रीर्वचनेन विष्णोः क्षीरोदधिं सासुरदेव संगो मम तस्माद् उदभूच लक्ष्मीः या पूजितेन्द्रेण रमा तवैका शक्तिस्वरैश्वर्य पुनः प्रदानात् शापान्मुने देवगणान् विमोच्य कटाक्षतस्ते हरिमापभूयः स्वं सर्वशक्तिर्न जितासि केनापि अन्यान् जयस्येव सदा शरण्या मातेव पत्नीव सुतेव वा त्वं विभासि भक्तस्य नमो नमस्ते ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः ओं श्रीमात्रे नमः।